चाकसीः यामिषं गिरिशन्तास्ते बिभक्षस्तवे शिवां गिरित्रदां गुरुमार्गं श्रीपुरुषं जगद शिवेन च सात्वा गिरिसाश्चापदामसि यदा नः सर्वमिज्जगद इक्ष्वगं सुमना असद अद्यवोचदविभक्ता प्रथमो दैव्योऽभिषग् अहीगुष सर्वा आन्यं वयं सर्वा आशया ददान्यः असव्यस्ताम्र अर्णोदमभृशमङ्गलः ये चेमागं रुद्रा अभितो दीक्षिषुता सहस्रशो वैशाखं हेर ईमहे असव्यो सर्पतिनीलग्रीवो विलोहितः उदैनं गोपा दृशन्नसन्नदहार्यः उदैनं विश्वाभूतानि सदृश्यमणियातिनः नमो अस्ति नीलग्रीवाय सहस्रमहादेवाय नमः नमो हिरण्यवाहवे सेनान्यै सान्यपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जनाय श्रीमते पदीनां पतये नमो नमो बब्लुसाय व्याजिनेन